ॐ ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरम् यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणां नमो भगवते पुरुषाय तुभ्यम् प्राणां नमो भगवते पुरुषाय तुभ्यम् ॐ नमो भगवते वासुदेवाय शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियम् कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। रमापतिपदां भोज परिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लादनारद पराशर पुण्डरीक व्यासम्बरीश शुकशौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानिमान् परमभागवतान् स्मरामि। ॐ नमो भगवते वासुदेवाय। जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजोवारिमृदां यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकम् सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सताम् वेद्यं वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणा निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतम् पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातराजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनाम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः।
नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यस्य भगवताख्या सर्वेषां भक्तिदानृणां स एव करुणा सिन्धुः बोधितात्मा गुरुर्मम तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात् श्रीमद्भागवताख्योऽयं प्रत्यक्ष कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय पीताम्बरङ्करविराजितशङ्खचक्रम् पीताम्बरकरविराजितचक्रशङ्खम् कौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासम् वातालयेशमनिशं हृदि भावयामि वातालयेशमनिशं हृदि भावयामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavat Mahapuran session. We are still in the first canto only. We have completed first 12 chapters and we'll straight away dive into the 13th chapter today. It's slightly longer. No matter how fast we will try, we are not going to finish it today. So we'll just go at our usual speed, leaving with rest to the God. And suppose few shlokas are remaining, doesn't matter. We'll do it in the next week and then go into 40. So we'll not have any fresh because it's about 60 verses. Mostly can complete some 40 and pushed on 50, but 60 is not going to be. So let's get into what today's day of Bhagavad has brought us here. So volunteers, please raise your hands. Me too. Why you me too? Okay. Let's start with you. So there is a conjunct, so K will have a pressure, that is Ritva. Om अथ त्रयोदशोऽध्यायः ॐ अथ त्रयोदशोऽध्यायः सूत उवाच सूत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिम् ज्ञात्वा गाधास्तिरनपुरम्. Hastinapuram. So there is a sandhi Nyatva Gadhastina. Nyatva Gadhastinapuram. Dayavapta vivitsitaha. Yavatah kritavan prashnan. Kshatta Kaushara-vagrataha. Jataika bhaktir govinde.
तेभ्यश्चोपररामः तेभ्यश्चोपररामः तेभ्यश्चोप तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वतः पृथा सूतः शारद्वतः पृथा गान्धारी द्रौपदी ब्रह्मन् गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोः अन्याश्च जामयः पाण्डोः ज्ञातयः ससुता स्त्रियः ज्ञातयः ससुताः स्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्रत्युज्जग्मुः प्रहर्षेण जग्मुः प्राणन्तन्वैवागतम् प्राणं तन्व इवागतम् अभिसङ्गम्य विधिवत् अभिसङ्गम्य विधिवत् परिष्वङ्गाभिवादनैः परिष्वङ्गाभिवादनैः मुमुचुः प्रेम बाष्पौघम् मुमुचुः प्रेम बाष्पौघम् विरह विरहौत्कण्ठ्यकातराः विरहौत्कण्ठ्यकातराः राजा तमहर्याञ्चक्रे राजा तमर्हयाश् राजा तमर्हयाश्चक्रे यास्नो याञ्चक्रे याञ्चक्रे राजा तमहर्याञ्चक्रे राजा तमर तमर्हयाञ्चक्रे राजा तमहर्याञ्चक्रे ओह, राजा तमर्हर्याञ्चक्रे. It is the ra is above तमहर्यान् the ha. या तम् अहर्यान् तम् अहर्यान् Tam aharyan. Raja tam aharyaञ्चक्रे. कृतासनपरिग्रहम् कृतासनपरिग्रहम् तं भुक्तवन्तं विश्रान्तम् तं भुक्तवन्तं विश्रान्तम् तं भुक्तवन्तम् आसीनौ सुखमासने आसीनौ सुखमासने प्रश्रयावनतो राजा प्रश्रयावनतो राजा प्राह तेषां च शृण्वताम् प्राह तेषां च शृण्वताम्. अथ त्रयोदशोऽध्यायः. सूत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिम् ज्ञात्वा गाथास्तिनः पुरम् तया वाप्तविवित्सितः यावत्तः कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः जातैक भक्तिर्गोविन्दे तेभ्यश्चोपर रामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्र सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वतः पृथा गान्धा गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः
पाण्डः पाण्डोः अन्याश्च जामयः पाण्डोः ज्ञातयः ससुतास्त्रियः ज्ञातयस् ज्ञातयः ससुतास्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्राणन्तन्व इवागतम् अभिसङ्गम्य विधिवत् परिवश परिष परिवश परिष्व परिष्वङ्ग परिष्वङ्गाभिवादनैः मुमुचुः प्रेम बाष्पौघम् विरहौत्कण्ठ्यकातराः राजा तम तमर्ह तमर तमहर तम तमर तमहर्याश्चक्रे तमहर्याञ्चक्रे कृतासन परिग्रहम् तं भुक्तवन्तं विश्रान्तम् आसीनौ सुखमासने प्रश्रया प्रश्रयावनतो राजा प्राह तेषां च शृण्वताम्. Suta continued, having ascertained the truth about the spirit from the sage Maitreya, in the course of his pilgrimage, Vidura returned to Hastinapura, for he had thereby come to know all that he wanted to know. Exclusive devotion to Sri Govinda having welled up in his heart, even before he could elicit replies to all the questions he had urged for solution by Maitreya, a descendant of the sage Kusaru, Vidura pressed no more for a reply to the remaining questions. Seeing him, their kinsmen come back. O sage Yudhishthira, the son of Dharma, the god of righteousness, and his younger brothers Bhima and others, Dhritarashtra and Yuyutsu, born Dhritarashtra's only surviving son, born of a Vaishya wife, Sutha, Kripa, Pritha, Gandhari, Dhritarashtra's devoted spouse and daughter of the king of Gandhara, Draupadi, the daughter of King Drupada, Subhadra, Arjuna's wife and Sri Krishna's younger sister, the grandmother of Parikshit, and Uttara, Abhimanyu's widow and Parikshit's mother, Kripi, Drona's widow and Kripa's younger sister, the mother of Ashwathama, and all the male and female relations of the late King Pandu, the father of Yudhishthira and his brothers, as well as all the other ladies and their sons, went forth in great joy to meet him, even as the organs would be roused into activity when life returned to a dead body. They all duly received him by embracing or greeting him and shed copious tears of love, overwhelmed as they were with anxiety caused by long separation. When he had taken his seat, the king duly paid his respects to him. When, after finishing his meal and after having reposed for some time, he was comfortably seated, the king addressed him in the presence of all, his head bent low with humility. सूत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिम् ज्ञात्वा गाधास्तिनपुरम् तया वाप्तविवित्सतः यावतः कृतवान् प्रश्नान् क्षत्ता कौशारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च सूतः शारद्वतः पृथा गान्धारी द्रौपदी ब्रह्मन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोः ज्ञातयः ससुतास्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्राणन्तन्वैवागतम् अभिसङ्गम्य विधिवत् परिष्वङ्गाभिवादनैः मुमुचुः प्रेम बाष्पौघम् विरहौत्कण्ठ्यकातराः राजा तम् महर्याञ्चक्रे
कृतासनपरिग्रहं तं भुक्तवन्तं विश्रान्तम् आसीनं सुखमासने प्रश्रयावनतो राजा प्राह तेषां च शृण्वताम्. Fine. Next 7 we will do straight for you. And then Shobhaji will continue the next 7. And then we will see how we will give the meaning. युधिष्ठिर उवाच युधिष्ठिर उवाच अपि स्मरथनो युष्मत् अपि स्मरथनो युष्मत् पक्षच्छाया समेधितान् पक्षच्छाया समेधितान् विपद्गणाद्विषाज्ञादेः विपद्गणाद्विषाज्ञादेः द्विषाज्ञादेः विषद्गणाद्विषाज्ञादेः मोचिता यत्समातृकाः मोचिताया यत्समातृकाः मोचिता या is not there. मोचिता यत्समातृकाः मोचिता यत्समातृकाः कया वृत्त्या वर्तितं वः कया वृत्त्या वर्तितं वः करेक्ट चरद्भिः क्षितिमण्डलम् शरद्भिः only cha क्षितिमण् because that sh is gone as vahas visarga, so only cha चरद्भिः क्षितिमण्डलम् चरद्भिः क्षितिमण्डलम् तीर्थानि क्षेत्रमुख्यानि तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले सेवितानीह भूतले भवद्विधा भागवताः भवद्विधा भागवताः तीर्थभूता स्वयं विभो तीर्थभूतात् स्वयं विभो भूतास् तीर्थभूताः स्वयं विभोः तीर्थीकुर्व विभोः विसर्ग is not there. तीर्थीकुर्वन्ति तीर्थानि तीर्थीकुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता स्वान्तस्थेन गदाभृता अपि नः सुहृदस्तात अपि न सुहृदस्तात् बान्धवः कृष्णदेवताः बान्धवाः कृष्णदेवताः दृष्टाश्रिता वा यदवः दृष्टाश्रुता वा यदवः स्वपुर्यां सुखमासते वपुर्यां सुखमासते इत्युक्तो धर्मराजेन इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् सर्वं तत्समवर्णयत् हानुभूतं क्रमशः यथानुभूतं क्रमशः विना यदुकुलक्षयम् विना यदुकुलक्षयम् नन्वप्रियं दुर्विषहम् नन्वप्रियं दुर्विषहम् नन्वप्रियं नृणां स्वयमुपस्थितम् नृणां स्वयमुपस्थितम् नावेदयत् स करुणः नावेदयत् स करुणः दुःखितां द्रष्टुमक्षमः दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमथावत्सीत् कञ्चित् कालमथावात्सीत् सत्कृतो देववत् सुखम् सत्कृतो देववत् सुखम् भ्रातुर्ज्येष्ठस्य श्रेयस्कृत्
भ्रातृ भ्रातृ भ्रातुर भ्रातुर् भ्रा- भ्रातुर्ज भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् सर्वेषां प्रीतिमावहन् युधिष्ठिर उवाच अपि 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 स्मरथ नो युष्मत् मरथ अपि स्मरथ नो युष्मत् पक्षश्चायासमेधिता पक्षच्छाया पक्षच्छायासमेधिताम् विपद्गणद्विषाज्ञादे नादेः मोचिता यत्समातृकाः कया वृत्तया वर्तितम् कया वृत्त्या वर्तितं वः कया वृत्ता कया वृत्तया वर्तितं वृत्तया वा no not वृत्तया वृत्त्या oh it is oh, okay half the not full the कया वृत्त्या वर्तितं वः correct चरद्भिः क्षितिमण्डलम् charadhihi because ksha is the visarga full charadhihi शरद्भिः क्षितिमण्डलम् I'll read that line again. yes कया वृत्त्या वर्तितं वः चरद्भिः क्षितिमण्डलम् तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भागवताः तीर्थभूताः तीर्थभूताः स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता mantasthena tas because visargassa स्वान्तस्थेन गदाभृता अपि correct न सुहृदस्ता अपि न सुहृदस्तात् बान्धवाः कृष्णदेवताः दृष्टाः is that correct? drushtashruta no drishtash दृष्टाश्रुता वा यदवः स्वपूर्यां सुखमासते स्वपुर्या short pu स्वपुर्या स्वपुर्यां सुखमासते very good इत्युक्तो धर्मराजेन सर्वं तत्सं समवर्णयत् यथानुभूतं क्रमशः विना यदुकुलक्षयम् good नान्व nanva nanva नन् priya नन्वप्रियं दुर्विषहं नृपां स्वन् nruna not rupa nruna नृणां नृणां स्व नृणां स्वमुपस्थितं स्वयं उपस्थितम् नृणां स्वयमुपस्थितं नन्वप्रियं दुर्विषहं नृणां स्वयमुपस्थितं good नावेदयत् सक नावेदयत् सकरुणां नावेदयत् स करुणः रुषाट् नावेदयत् सकरुणः दुःखिनार्दुष्टुमक्षमः दुःखितान् दुःखितान् द्रष्टुमक्षमः किञ्चिदत्कालमथ कञ्चित् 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 कालमथावात्सीत् सत्कृतो देववत्सुखं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां मावहन् very good thank you bye and Yudhishthira said, no sorry. we'll read the meaning later we'll Okay. complete so we'll get Shobhaji first we'll do it all together and after that we will read one more of a set and then we will do the whole meaning we'll print one
Yeah, after Shobhaji, we will have Radha Krishnanji also do till 27 before we do the meaning. Number 15. Abhibhradaryamadandam अबिभ्रदर्यमादण्डम् यथावदघकारिषु यथावदघकारिषु यावद्दधारशूद्रत्वम् यावद्दधारशूद्रत्वम् चापाद्वर्षशतं यमः शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यः युधिष्ठिरो लब्धराज्यः दृष्ट्वा पौत्रं कुलन्धरम् दृष्ट्वा पौत्रं कुलन्धरम् भ्रातृभिर्लोकपालाभैः भ्रातृभिर्लोकपालाभैः मुमुदे परया श्रिया मुमुदे परया श्रिया एवं गृहेषु सक्तानाम् एवं गृहेषु सक्तानां प्रमत्तानां तदीहया प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः अत्यक्रामदविज्ञातः कालः परमदुस्तरः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रम् राजन्निर्गम्यतां शीघ्रम् पश्येदं भयमागतम् पश्येदं भयमागतम् प्रतिक्रियानयस्येह प्रतिक्रियानयस्येह कुतश्चित् कर्हिचित् प्रभो कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः स एव भगवान् कालः सर्वेषां नः समागतः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयम् येन चैवाभिपन्नोऽयम् प्राणैः प्रियतमैरपि प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्राः पितृभ्रातृसुहृत्पुत्राः हतास्ते विगतं वयः हतास्ते विगतौ वयः आत्मा च जरया ग्रस्तः आत्मा च जरया ग्रस्तः परगेहमुपाससे परगेहमुपाससे अबिभ्रदर्यमादण्डम् यथावदघकारिषु यावद्दधारशूद्रत्वम् शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराजः दृष्ट्वा पौत्रं कुलन्धरम् भ्रातृभिर्लोकपालाभैः मुमुदे परया श्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया
त्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतम् प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः सर्वेषान्नः समागतः येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्राः हतास्ते विगतं वयः आत्मा च जरया ग्रस्तः परगेहमुपाससे. Thank you, Shubhaji. That is Radha Krishnan ji. You can come over. We'll do for you till 27. Aho mahiyasi jantoh अहो महीयसी जन्तोः जीविताशायया भवान् जीविताशायया भवान् भीमापवर्जितं पिण्डम् भीमापवर्जितं पिण्डम् आदत्ते गृहपालवत् आदत्ते गृहपालवत् अग्निर्निसृष्टो दत्तश्च अग्निर्निसृष्टो दत्तश्च अग्निर्निसृष्टो दत्तश्च not निसृष्टो अग्निर्निसृष्टो अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिताः गरोदाराश्च दूषिताः हृतं क्षेत्रं धनं येषाम् हृदं क्षेत्रं धनं येषाम् तद्दत्तैरसुभिः कियत् तत्तैरसुभिः कियत् Correct. तस्यापि तव देहोऽयम् कृपणस्य जिजीविषोः परैत्यनिच्छतो जीर्णः परैत्यनिच्छदो जीर्णः जरया वाससी इव गतस्वार्थमिमं देहम् विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः स वै धीर उदाहृतः यस्वकात् परतो यस्वगात्परतो वेह जात निर्वेद आत्मवान् हृदि कृत्वा हरिङ्गेहात् प्रव्रजेत् स नरोत्तमः प्रव्रजेत् स नरोत्तमः Correct. अथोदिचीन् दिशं यातु
अथोदिजीन्ति शय्यातु स्वैरज्ञातगतिर्भवान् स्वैरज्ञादगतिर्भवान् इतोर्वाक्यप्रायशः कालः इतोर्वाक्परायशः कालः इदोर्वाक्प्रायशः कालः पुंसां गुणविकर्षणः पुंसां गुणविकर्षणः Good. Is that it? Aho mahiyasi. From there, 22. Okay. अहो महीयसी जान्तः अहो जन्तोः महीयसी जन्तः जन्तोः अहो Is it जन्तोः? महीयसी जन्तोः अहो महीयसी जन्तोः जीविताशायया भवान् भीमापवर्जितं पिण्डम् आदत्ते गृहपालवत् अग्निर्सृष्टो दत्तश्च Nir is not there. Agnir nisrishto. अग्निनिसृष्टो दत्तश्च गरोदाराश्च दूषिताः हृदं क्षेत्रं धनन्येषां तत्तथैरसुभिः कियत् तस्यापि तव देहोऽयं कृपणस्य विशोः परैत्यनिच्छतो जीर्णः जरयावाससीव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जह्यात् स वै धीर उदाहृतः यः स्वकात् परतो वेह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिङ्गेहात् प्रव्रजे स नरोत्तमः अधोदीजिन्ति वै यातु अधोदीजिन्ति संयातु स्वैरज्ञातगतिर्भवान् इदोर्वाक्प्रायशः कालः पुंसां गुणविकर्षणः. Excellent, Radha Krishnan ji. Thank you. Sachiv ji, you can come in now to read meaning from all that we have started from Yudhishthira Vacha. Yudhishthira said, "Do you remember us, brought up under your fostering care, like young birds that flourish under the protective wings of their parents? How with your mother we were delivered by you from a host of calamities, like poisoning and fire. How did you manage to keep your body and soul together during your peregrinations on the terrestrial globe? And what places of pilgrimage and principal sacred spots did you visit on the face of the earth? Devotees of God like you, my Lord, are not only consecrated themselves, but it is they who revive the sanctity of sacred places that get polluted by the contact of sinners. By the living presence of Lord Vishnu, the wielder of a mace, in their heart. Dear uncle, are our friends and relations, the Yadavas, who look upon Sri Krishna as their deity, doing well in their own city, Dwaraka? Did you happen to see or even hear of them?" Thus interrogated by the pious King Yudhishthira, he narrated in order all that he had known at first hand from Uddhava, omitting, of course, the extermination of the Yadava race. Compassionate by nature, he could not bear to see his kinsmen in distress. Hence, he did not break to them that unpleasant news, which was more than they could bear, for he knew that it would come to be known to the people of its own accord. Adored by his kinsfolk as a veritable god, he lived comfortably at Hastinapura for some time, anxious to do good to his eldest brother Dhritarashtra and bringing delight to all. Aryama
the second of the 12 sons of Aditi, who preside over the sun successively every month, why Srimad Bhagavata number 12, duly carried on the duties of punishing the evildoers during the 100 years. Yama, the god of justice, tenanted the body of a Shudra as Vudhara under a curse pronounced by the sage Mandavya. Having got back his kingdom and seen the face of a grandson capable of upholding the traditions of the family, Yudhishthira, in his supreme splendor, rejoiced with his younger brothers, who were as powerful as the guardians of the various worlds. In this way, time, whose movements are most difficult to control, passed unnoticed by them, attached as they were to their home, and had lost sight of their goal for the time being on account of their remaining engrossed in worldly activities. Perceiving this, Vidura said to Dhritarashtra, "Look here, a terrible time has come. Let us therefore soon be away, my royal brother. That all-powerful time, the time of death, has come upon us all, which cannot be averted on any account and under any circumstance. Overtaken by it, a man is immediately made to part with his life, which is most dear to him, to say nothing of other things such as wealth and so on. Your uncles Bhishma and Somadatta, your brother and cousin Pandu and Bhurishrava, your relations such as your brothers-in-law Shakuni and Shalya, your son-in-law Jayadratha, and so on, nay, your own sons Duryodhana and others have been killed. Your days are almost ended, and your body is overcome with old age. And what is worst, you are living under the roof of another king, Yudhishthira, who was your mortal enemy till yesterday. Oh, how strong is the desire in a living being to survive, impelled by which you accept the morsels of food thrown to you by Bhima, even like a dog. What do you expect to achieve through a life depending on the goodwill of those whose dwelling was set on fire, to whom poison was administered, whose wedded wife was subjected to ignominy in open court, nay, whose lands and other possessions were seized, all with your connivance? How foolish of you that you still desire to live. Like tattered clothes, your age-worn body will nonetheless leave you, however reluctant you may be to cast it off. Therefore, free from worldly attachment and shaking off all bondage, he who drops this body, which is no longer of any use to him, away from and unknown to his kith and kin, he alone is spoken of as wise. Fed up with this world either by himself or by another's precept, and with a subdued mind, and holding Sri Hari in his heart, he who leaves his home as a recluse is foremost among men. Therefore, unnoticed by your kinsmen, proceed to the north. The Himalayan region for the time which will come hereafter will be mostly such as would take away the virtues of men. Thank you, Sanjeevji. Those who are in Eknathi Bhagavad session, they might have seen that connect at that 12th, 13th verse. That he narrated everything but except that extermination of Yadavaris, it says at 12. Omitting that part, he has said. So those who are, you know what is happening out over there. Yudhishthir, and those who don't know, doesn't matter. Eventually it will come in the 11th skanda, so nothing to that. युधिष्ठिरवाच अपि स्मरथनो युष्मत् पक्षच्छाया समेधितान् विपद्गणाद् विषाज्ञादेः मोचिता यत्समातृकाः कया वृत्त्या वर्तितं वः चरद्भिः क्षितिमण्डलम् तीर्थानि क्षेत्रमुक्तानि सेवितानीह भूतले भवद्विधा भागवताः तीर्थभूता स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तस्थेन गदाभृता अपि न सुहृदस्तात बान्धवः कृष्णदेवताः दृष्टा श्रुता वा यदवः स्वपुर्यां सुखमासते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत्
यथानुभूतं क्रमशः विना यदुकुलक्षयम् नन्वप्रियम् दुर्विषहम् नृणाम् स्वयमुपस्थितम् नावेदयत् स करुणः दुःखितान् द्रष्टुमक्षमः कञ्चित् कालमथावात्सीत् सत्कृतो देववत्सुखम् भ्रातुर्ज्येष्ठस्य श्रेयस्कृत् सर्वेषां प्रीतिमावहन् अबिभ्रद्दर्यमादण्डम् यथा वदघकारिषु यावद्दधार शूद्रत्वम् शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यः दृष्ट्वा पौत्रं कुलन्धरम् भ्रातृभिर्लोकपालाभैः मुमुदे परया श्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामदविज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रम् पश्येदं भयमागतम् प्रतिक्रिया न यस्येह कुतश्चित् कर्हिचित् प्रभो स एव भगवान् कालः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयम् प्राणैः प्रियतमैरपि जनः सद्यो वियुज्येत किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्राः हतास्ते विगतं वयः आत्मा च जरया ग्रस्तः परगेहमुपाससे वहो महीयसी जन्तोः जीविताशाय या भवात् भीमापवर्जितं पिण्डम् आदत्ते गृहपालवत् अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिताः धृतं क्षेत्रं धनं येषाम् तन्दत्तैरसुभिः कियत् तस्यापि तव देहोऽयम् कृपणस्य जिजीविषोः परैत्यनिच्छतो जीर्णः जरया वाससीव गतस्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अविज्ञातगतिर्जैषात् स वै धीरोदाहृतः यस्वकात् परतो वेह जातनिर्वेद आत्मवान् हृदि कृत्वा हरिङ्गेह प्रव्रजेत् स नरोत्तमः हठोदीचिन्दिशं यातु स्वैरज्ञातगतिर्भवात् इतोर्वाक् प्रायशः कालः पुंसां गुणविकर्षणः. Good. Such lovely verses we read. Next. So we have Shri Hariji. Okay. So next, who's starting first? Shri Hariji or Nikhila ji? Yeah, I will start. Okay, so we'll do till 35, huh? Oh, these verses are big. We can do till, okay, let's see how it goes. एवं राजा विदुरेणानुजेन एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः प्रज्ञाचक्षुर्बोधित आजमीढः छित्त्वा स्वेषु स्नेहपाशान्द्रढिम्नः छित्त्वा स्वेषु स्नेहपाशान्द्रढिम्नः निश्चक्रामभ्रातृसन्दर्शिताध्वा निश्चक्रामभ्रातृसन्दिर्शिताध्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी पतिव्रता चानुजगाम साध्वी हिमालयन्यस्तदण्डप्रहर्षम् हिमालयन्यस्तदण्डप्रहर्षम्
मनस्विनामिव सत्सम्प्रहारः मनस्विनामिव सत्सम्प्रहारः अजातशत्रुः कृतमैत्रो हुताग्निः अजातशत्रुः कृतमैत्रो हुताग्निः विप्रान्नत्वातिलगो भूमिरुक्मैः विप्रान्नत्वा तिलगो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलीं च न चापश्यत् पितरौ सौबलीं च तत्र सञ्जयमासीनम् तत्र सञ्जयमासीनम् तच्छोद्विग्नमानसः पप्रच्छोद्विग्नमानसः गावल्गणे क्व नः सातः गावल्गणे क्व नास् गावल्गणे क्व नस्तातः वृद्धो हीनश्च नेत्रयोः वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता अम्बा च हतपुत्रार्ता पितृव्यः क्व गतः सुरत् पितृव्यः क्व पितृव्यः क्व गतः सुहृत् अपि मय्यकृतप्रज्ञे अपि मय्यकृतप्रज्ञे हतबन्धुः स भार्यया हतबन्धुः स भार्यया आशंसमानः शमलम् आशंसमानशमलम् गङ्गायां दुःखितोपतत् गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डौ पितर्युपरते पाण्डौ सर्वान् सुहृदः शिशून् सर्वान् सुहृदः शिशून् अरक्षतां व्यसनतः अरक्षतां व्यसनतः पितृव्यौ क्व गतावितः पितृव्यौ क्व गतावितः I think you can do it. Yeah. एवं राजा If you want विदु to take the pitch higher, you take to your original pitch. ओके एवं राजा विदुराण एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधित आजमीढः छित्त्वा स्वेषु स्नेहपाशान् दृढिम्नः निश्चक्राम भ्रातृसन्दर्शित निश्चक्राम भ्रातृसन्दर्शिताध्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयन्यस्तदण्डप्रहर्षम् मनस्विनामिव सत्सम्प्रहारः अजातशत्रुः कृतमैत्रो हतु अजातशत्रुः कृतमैत्रो हुतग्निः Utagni. Oh, sorry. अजातशत्रुः कृतमैत्रो हुताग्निः विप्रान्नत्वातिलो विप्रान्नत्वातिलगो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत्पितरौ सौबलीं च तत्र सञ्जयमासीनम् पप्रच्छोद्विग्नमानसः गावल्गणे क्व नस्तातः वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता पितृ अम्बा च हतपुत्रार्ता पितृव्यः क्व गतः Pitru is not a dirgha. Pitruvya. Pitruvya. अम्बा च हतपुत्रार्ता पितृव्यः
वगतः सुहृत् अपि प्रज्ञे अत बन्धुः स भार्यया आशौ समानः शमलं गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डौ सर्वान्नः सुहृदः शिशून् आरक्षतां व्यसनतः पितृव्यौ क्वगतावितः. Very good. Thank you, Sriharuji. Sachinji. Thus instructed by Vidura, his younger brother, the blind king Dhritarashtra, a descendant of Ajamidha, had his mind's eye opened, cutting asunder the strong ties of affection that bound him to his kinsmen. He departed, his brother Vidura himself acting as his guide. Perceiving that her husband was proceeding to the Himalayas, which afforded great delight to recluses, those who have taken a vow of non-violence, even as a righteous combat on the battlefield delights a heroic warrior, the virtuous Gandhari, the daughter of King Subala, too, who had taken a vow of devoted service to her lord, followed him in his journey. Having said his Sandhya prayers and poured oblations into the sacred fire, and having bowed to the Brahmanas and bestowed on them gifts of sesame seeds, cows, lands, and gold, King Yudhishthira, who looked upon none as his enemy, entered the apartments of his elders for his daily salutations, but failed to perceive either of his uncles or even his aunt, Gandhari. With an anxious heart, he asked Sanjaya, Dhritarashtra's counselor and trusted servant, who was sitting there, Sanjaya, son of Gavalgana, where is our aged uncle who is blind too? Where is my aunt, grieved at the loss of her sons? And where is my younger uncle gone, who was so kindly disposed towards us? Distressed at the loss of his near and dear ones, and apprehending ill treatment from my foolish self, may it be that he has thrown himself into the Ganga along with his wife? After the death of our father, King Pandu, it was our uncles who protected us all, their children, against a series of calamities, tender of age as we were. Ah, where have they gone from here? Yes, thank you, Motif. We will start with you. Sutavacha. Suta uvacha कृपया स्नेहवैक्लव्यात् कृपया स्नेहवैक्लव्यात् विरह सूतो विरहकर्षितः सूतो विरहकर्षितः आत्मेश्वरमचक्षाणः आत्मेश्वरत्वचक्षाणः न प्रत्याहाति पीडितः न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्याम् विमृज्याश्रूणि पाणिभ्याम् विष्टभ्यात्मानमात्मना विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्युचे अजातशत्रुं प्रत्युचे प्रभोः पादावनुस्मरन् प्रभोः पादावनुस्मरन् सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मश्वेरमचक्षुणः आत्मश्वेन आत्मेश्वर आत्मेश्वरमचक्षणाः न चक्षाणः आत्मेश्वरमचक्षाणाः sorry not a dirgha चक्षाणः आत्मेश्वरमचक्षाणः न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्यां विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्युचे
प्रभोः पादावनुस्मरन्. Yes. Pratikji. Suta continued, sore afflicted with grief and overwhelmed with affection at the sudden disappearance of his master, and feeling very sad on account of his separation from him, Sanjaya, who too was a Suta by birth, could not utter a word in reply. Then, wiping the tears with his hands and steadying his mind by recourse to reason, he replied to Yudhishthira as follows, with his thought fixed on the feet of his lord Dhritarashtra. सुतवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमचक्षाणः न प्रत्याहाति पीडितः विमृज्याश्रूणि पाणिभ्याम् विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्युचे प्रभोः पादावनुस्मरन्. Continue. Sanjay Uvacha. Sanjaya Uvacha. Naham vedavyavasitam. Naham vedavyavasitam. Pitrorvah kulanandana. Pitrorvah kulanandana. Gandharya va mahabaho. Gandharya va mahabaho. Mushitosmi mahatmatihi. Mushitosmi mahatmavihi. Atha jagama bhagavan. Atha jagama bhagavan. नारदः तुम्बुरुः नारदः तुम्बुरुः प्रत्युत्थायाभिवाद्याः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव सानुजोऽभ्यर्चयन्निव. सञ्जय उवाच नाहं वेदव्यवसितम् नाहं वेदव्यवसितं पित्रोर्वः कुलनन्दन गान्धर्या वा महाबाहो मुषितोऽस्मि महात्मभिः. अथा जगाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्थायाभिवाहाद्याः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव. Sanjaya said, I know neither the resolve of your uncles nor of your aunt. O delight of your race, I have been deceived by those noble souls. O Lord with mighty arms. In the meantime came the divine sage Narada, accompanied by the sage Tumburu. Yudhishthira went forth with his younger brothers to receive them, and after greeting them, spoke with great reverence. Sanjay Uvacha Naham vedavyavasitam pitrorvah kulanandana Gandharya va mahabaho Mushitosmi mahatmabhihi Atha jagama bhagavan Narada saha tumburuho Pratyutthayaabhivadyaha Sanujobhyarchayanniva. Now Nikhila ji will do till 40 and immediately thereafter Aruna ji. Oh, you removed your hand. Aruna ji, you still want to do it? Aruna ji, hand raise you have removed. Do you still want to do? Yes or no? Yes, I will do. Okay. Okay, Rajeshwari ji has raised her hand now. Okay. So then between both of you, we will see there. Okay, let's do it. We have 5 more minutes for daily Gita. We will squeeze in the rest. Yudhishthira Uvacha युधिष्ठिर उवाच Naham Veda Gatim Pitroho नाहं वेद गतिं पित्रोः
भगवन् क्व गतावितः भगवन् क्व गतावितः अम्बावाहतपुत्रार्ता अम्बावाहतपुत्रार्ता क्व गता च तपस्विनी क्व गता च तपस्विनी कर्णधारैवापारे कर्णधारयिवापारे भगवान् पारदर्शकः भगवान् पारदर्शकः अथा बभाषे भगवान् अथा बभाषे भगवान् नारदो मुनिसत्तमः नारदो मुनिसत्तमः मा कञ्चन शुचो राजन् मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् यदीश्वरवशं जगत् लोकाः सपालायस्येमे लोकाः सपालायस्येमे वहन्ति बलिमीशितुः वहन्ति बलिमीशितुः संयुनक्ति भूतानि स संयुनक्ति भूतानि स एव वियुनक्ति च स एव स एव वियुनक्ति च वियुनक्ति च वियुनक्ति युधिष्ठिर उवाच नाहं वेद गतिं पित्रोः भगवन् क्व गतावितः अम्बावाहतपुत्रार्ता क्व गता च तपस्विनी कर्णधारा इवापारे भगवान् परदर्शकः अथा बभाषे भगवान् नारदो मुनिसत्तमः मा कञ्चन शुचो राजन् यदीश्वरवशं जगत् लोकाः सपालास्येमे वहन्ति बलिमीशितुः ससंयुनक्ति संयुनक्ति भूतानि स एव वियुनक्ति च. Yes, very nice, Nikhila ji. Thank you. Aruna ji, we'll do for you 5 verses. यथा गावो नसि प्रोताः यथा गावो नसि प्रेताः प्रोताः my dear. यथा गावो नसि प्रोताः It's not preta. Meaning will only go, no? तन्त्यां बद्धा स्वदामभिः तन्त्यां बद्धा स्वदामभिः वाक्तन्त्यान्नामभिर्बद्धाः वाक्तन्त्यान्नामभिर्बद्धाः वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणाम् संयोगविगमाविह इच्छया क्रीडितुः स्याताम् तथैवेशेच्छया नृणाम् यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न चोभयम् सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यम् अज्ञानकृतमात्मनः कथं त्वनाथाः कृपणाः वर्तेरंस्ते च मां विना कालकर्मगुणाधीनः
देहोऽयं पाञ्चभौतिकः देहोऽयं पाञ्चभौतिकः कथमन्यांस्तु गोपायेत् कथमन्यास्तु गोपायेत् सर्पग्रस्तो यथा परम् सर्पग्रस्तो यथा परम् यथा गावो नसि प्रोताः तन्त्यां बद्धाः स्वदामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति वाक्तन्त्यां नामभिर्बद्धाः वहन्ति बलिमीशितु यथा क्रीडोपस्कराणां संयोगविगमाविह इच्छया क्रीडितुः स्यातां तथैवेषेच्छया नृणाम् यन्मन्यसे ध्रुवं लोकम् अध्रुवं वा न भयम् सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्मात् जहृङ्गः वैक्लव्यम् अज्ञानकृतमात्मनः कथं त्वनाथ कृपणाः वर्तेरंस्ते च मां विना कालकर्मगुणाधीनः देहोऽयं पाञ्चभौतिकः कथमन्यास्तु गोपायेत् सर्पग्रस्तो यथा परम्. Thank you, Arunaji. Rajeshwari ji, we'll start for you from 46 till 49 we will do. Ahastani sahastanam. Ahastani sahastanam. Apadani chatushpadam. Apadani chatushpadam. Falguni tatra mahatam. Falguni tatra mahatam. Jivo jivasya jivanam. Jivo jivasya jivanam. Tadidam bhagavan rajan. Taditam bhagavan rajan. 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 Eka. Eha, not meka. Eka atmatmanam swadruk. Eka atmatmanam swadruk. Antaronantaro bhati. Antaronantaro bhati. Pashyatam mayayorudha. Pashyatam mayayorudha. Soyamadya maharaja. Soyamadya maharaja. Bhagavan bhuta bhavanaha. Bhagavan bhuta bhavanaha. Kalarupovatirnosyam. Kalarupovatirnosyam. Abhavaya suradvisham. Abhavaya suradvisham. Nishpaditam deva krityam. Nishpaditam deva krityam. Avashesham pratikshate. Avasesham pratikshate. Tavadyuyam avekshadvam. Tavadyuyamavekshadvam. Avedyavadiheshwaraha. Bhavedyavadiheshwaraha. Continue. Apahastani sahastanam. Apmadani chatushpadam. Phalguni tatra mahatam. Jivo jivasya jivanam. Tadidam bhagavan rajan. Eka atmatmanam swadruk. Antaronantaro bhati. Pashyatam mayayorudha. Soyamadya maharaja. Bhagavan bhuta bhavanaha. Kalarupovatirnosyam. Abhavaya suradvisham.
निष्पादितं देवकृत्यम् अवशेषं प्रतीक्षते तावद्यूयमवेक्षध्वं भवद्यावदिभेश्वरः. Thank you, Jay. Next week, we will start with you. You will continue next week to complete the chapter. And the Okay. meaning part of this also we will see next week, so that we don't delay the daily Gita, which is 5 minutes late already. We'll read the meaning of these verses and then we will go to the next. And I will also chant this whole thing, which I have not chanted from 30th verse in the next week. And if your curiosity is holding, you can't hold your curiosity, then you please read the meaning and read the meaning of the next verses, which we are going to do, so that in the mind, there is a completion of the chapter. So we can still do better. So we could have done all the 10 verses, but because it's already 10:20 in Singapore, can't delay the daily Gita. So please take it as a homework or a curiosity or just read it over. No need to do the Sanskrit verses. Just see the English of the verses that we have there. Let's go for the closing prayers and we pick it up next week. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् ओम श्री कृष्ण कृष्णार्पणमस्तु Hari Om, everyone. हरि ओम. Thank you for Thank joining. you. And yes, we are having a great week and we will improve and we will complete hopefully one day even 60 verses in one class session. Thank you very Thank you, much. ma'am. Thank you. Shubharatri. Hari Om. Shubharatri. Thank you. Thank you, Varsha ji. Thank you, Ji. Hari Om.